श्रीमद्रामायणे सुन्दरकाण्डे षष्टितमः सर्गः। तस्य तद्वचनं श्रुत्वा वालिसूनुरभाषत। अयुक्तं तु विना देवीं दृष्टवद्भिश्च वानराः। समीपं गन्तुमस्माभिः राघवस्य महात्मनः। दृष्टा देवी न चानीता इति तत्र निवेदनम्। अयुक्तम् इव पश्यामि भवद्भिख्यातविक्रमैः। न हि न प्लवने कच्चित् नाभि कच्चित् पराक्रमे। तुल्यः समरदैत्येषु लोकेषु हरिसत्तमाः। तेष्वेवं हतवीरेषु राक्षसेषु हनूमता। किमन्यदत्र कर्तव्यं गृहीत्वा याम जानकीं। रामलक्ष्मणयोर्मध्ये न्यस्याम जनकात्मजां। किं व्यलीकैस्तु तान् सर्वान् वानरान् वानरर्षभान्। वयमेव हि गत्वा तान् हत्वा राक्षसपुङ्गवान्। राघवं द्रष्टुमर्हामः सुग्रीवं सह लक्ष्मणं। तमेवं कृतसङ्कल्पं जाम्बवान् हरिसत्तमः। उवाच परमप्रीतो वाक्यम् अर्थवदर्थवित्। नैषा बुद्धिर्महाबुद्धे यद्ब्रवीषि महाकपे। विचेतुं वयमाज्ञप्ता दक्षिणां दिशमुत्तमां। नानेतुं कपिराजेन नैव रामेण धीमता। कथञ्चिन्निर्जितां सीताम् अस्माभिर्नाभिरोचयेत्। राघवो नृपशार्दूलः पुलम्यपदिशन् स्वकं। प्रतिज्ञाय स्वयं राजा सीता विजयमग्रतः। सर्वेषां कपिमुख्यानां कथं मिथ्याकरिष्यति। विफलं कर्म च कृतं भवेत् तुष्टिर्न तस्य च। वृथा च दर्शितं वीर्यं भवेत् वानरपुङ्गवाः। तस्माद् गच्छाम वै सर्वे यत्र रामः स लक्ष्मणः। सुग्रीवश्च महातेजाः कार्यस्यास्य निवेदने। न तावदेषामतिरक्षमाणो यथा भवान् पश्यति राजपुत्र। यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिं। न तावदेषामतिरक्षमाणो यथा भवान् पश्यति राजपुत्र। यथा तु रामस्य मतिर्निविष्टा तथा भवान् पश्यतु कार्यसिद्धिम्। इत्यार्षे श्रीमद्रामायणे सुन्दरकाण्डे षष्टितमः सर्गः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। आञ्जनेयमूर्ति की जय। सद्गुरुनाथ महाराज की जय।